Chapter 48. मुदासुरौघैस्त्वम् उदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदुदरस्वैरमुलूखले लगन् अदूरतो द्वौ कुकुभावुदैक्षताः कुबेरसूनुर्नलकूबराभिदः परो मणिग्रीव इति प्रथां गतः महेशसेवाधिगतश्रियोन्मदौ चिरं किल त्वद्विमुखावखेलताम् सुरापगायां किल तौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलिपरौ स नारदो भवत्पदैकप्रवणो निरैक्षत भिया प्रिया लोकम् उपात्तवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवाम् अवाप्तौ ककुभात्मतां चिरं हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहां गतौ व्रजान्ते कुकुभौ बभूवतुः अतन्द्रमिन्द्रद्रयुगं तथाविधं समेयुषा मन्थरगामिना त्वया तिरायितोलुखलरोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभाजिशाखिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणाद् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादाद् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिम् उत्तमां ततस्तरुद्धारणदारुणारव प्रकम्पि सम्पातिनि गोपमण्डले विलज्जितत्वज्जननीमुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः महीरुहोर्मध्य गतो बतार्बको हरे प्रभावात् अपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् नारायण अखिलगुरो भगवन् नमस्ते।